एकदन्तं चतुर्हस्तं पाशवङ्कुशधारिणं रथं च वरदं हस्तीर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरा नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः एतदथर्वशीर्षयोधीते ब्रह्मभूयाय कल्पते सर्वविघ्ने नवाध्यते सर्वत्रगुणमेधते पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयते सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवते धर्मार्थकाममोक्षं च विन्दति निरमथर्वशीर्षमशिष्याय न देयम् यो यदि मोहाद्यास्यति सपापीयान् भवते सहस्रावर्तनाद्यं काममधीते दमनेन साधयेत् अनेन गणपतिमभिषिञ्चति सवाग्मे भवते चतुर्थ्यामनस्नं जपति सविद्यावान् भवते यथर्वणवाक्यम् ब्रह्माद्यावरणं विद्यानभिवेदि कदाचनेति यो दूर्वाङ्कुरैर्यजति वै श्रवणापमो भवते यो राजेर्यजति अयशोवान् भवते समेधावान् भवति यो मोदकसहस्रेण यजते वाञ्छितफलमवाप्नोति यस्याज्यसमिद्भिर्यजते सर्वं लभते अष्टो ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमासन्निधौ वायत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते सर्वविद्भवति य एवं वेद नित्युपनिषत् सहनावतु सहनौ भुनक्ता सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः।